जय जय श्री राधे। आप सभी मित्रों को राधे राधे। स्वागत है आपका हमारे चैनल में। आज के इस वीडियो में मैं आप लोगों को श्री अन्नपूर्णा स्तोत्र बता रहा हूँ। नित्य इस स्तोत्र का पाठ करने से, इस स्तोत्र का वाचन करने से, केवल श्रवण मात्र से माँ अन्नपूर्णा की असीम कृपा हमारे ऊपर होती है। हमारे घर में किसी भी चीज़ का अभाव नहीं रहता। धन धान्य सुख संपत्ति सब कुछ देने वाली है माँ अन्नपूर्णा। तो नित्य इस स्तोत्र का श्रवण करें, मेरे साथ इस स्तोत्र को गाएं। नित्यानंद करी वराभय करी सौंदर्य रत्ना करी निर्धूताखिल घोर पावन करी प्रत्यक्ष माहेश्वरी। प्रालेयाचल वंश पावन करी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। नाना रत्न विचित्र भूषण करी हेमांबराडंबरी मुक्ताहार विलंबमान विलसत् वक्षोजकुंभांतरी। काश्मीरागरुवासिता रुचिकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। योगानंद करी रिपुक्षय करी धर्मार्थ निष्ठा करी चंद्रार्कानल भासमान लहरी त्रैलोक्य रक्षा करी। सर्वैश्वर्य समस्त वांछित करी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। कैलासाचल कंदरालय करी गौरी उमा शंकरी कौमारी निगमार्थ गोचर करी ओंकार बीजाक्षरी। मोक्ष द्वार कपाट पाटन करी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। दृश्यादृश्य विभूति वाहन करी ब्रह्मांड भांडोदरी लीला नाटक सूत्र भेदन करी विज्ञान दीपांकुरी। श्री विश्वेश मनः प्रसादन करी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। उर्वे सर्वजनेश्वरी भगवती मातान्नपूर्णेश्वरी वेणी नील समान कुंतलहरी नित्यान्नदानेश्वरी। सर्वानंद करी सदा शुभ करी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। आदिक्षांत समस्त वर्णन करी शंभोस्त्रिभावा करी काश्मीरात्रिजलेश्वरी त्रिलहरी नित्यांकुरा शर्वरी। कामाकांक्ष करी जनोदय करी काशीपुराधीश्वरी। भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। देवी सर्वविचित्ररत्नरचिता दाक्षायणी सुंदरी वामे स्वादुपयोधरा प्रियकरी सौभाग्यमाहेश्वरी। भक्ताभीष्टकरी सदा शुभकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। चन्द्रार्कानलकोटिकोटिसदृशा चन्द्राशुबिम्बाधरी चन्द्रार्काग्निसमानकुण्डलधरी चन्द्रार्कवर्णेश्वरी। माला पुस्तकपाशसाङ्कुशधरी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। शत्रत्राणकरी महाभयकरी माता कृपा सागरी साक्षान्मोक्षकरी सदा शिवकरी विश्वेश्वरी श्रीधरी। दक्षाक्रन्दकरी निरामयकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। अन्नपूर्णे सदा पूर्णे शंकर प्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि च पार्वती। माता च पार्वती देवी पिता देवो महेश्वरः बान्धवाः शिवभक्ताश्च स्वदेशे भुवनत्रयम्। नित्यानन्दकरी वराभयकरी सौन्दर्यरत्नाकरी निर्धूताखिलघोरपावनकरी प्रत्यक्षमाहेश्वरी। प्रालेयाचलवंशपावनकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। नानारत्नविचित्रभूषणकरी हेमाम्बराडम्बरी मुक्ताहारविलम्बमानविलसत् वक्षोजकुम्भान्तरी। काश्मीरागरुवासितारुचिकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। योगानन्दकरी रिपुक्षयकरी धर्मार्थनिष्ठाकरी चन्द्रार्कानलभासमानलहरी त्रैलोक्यरक्षाकरी। सर्वैश्वर्यसमस्तवाञ्छितकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। कैलासाचलकन्धरालयकरी गौरी उमा शंकरी कौमारी निगमार्थगोचरकरी ओंकार बीजाक्षरी। मोक्षद्वारकपाटपाटनकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। दृश्यादृश्य विभूति वाहन करी ब्रह्मांड भांडोदरी लीला नाटक सूत्र भेदन करी विज्ञान दीपांकुरी। श्री विश्वेश मनः प्रसादन करी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। उर्वी सर्वजनेश्वरी भगवती मातान्नपूर्णेश्वरी वेणी नील समान कुंतलहरी नित्यान्नदानेश्वरी। सर्वानंद करी सदा शुभ करी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। आदिक्षांत समस्त वर्णन करी शंभोस्त्रिभावा करी काश्मीरात्रिजलेश्वरी त्रिलहरी नित्यांकुरा शर्वरी। कामाकांक्ष करी जनोदय करी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। देवी सर्वविचित्र रत्न रचिता दाक्षायणी सुंदरी वामे स्वादुपयोधरा प्रियकरी सौभाग्यमाहेश्वरी। भक्ताभीष्टकरी सदा शुभकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। चंद्रार्कानलकोटि कोटि सदृशा चंद्राशुबिंबाधरी चंद्रार्काग्निसमान कुंडलधरी चंद्रार्कवर्णेश्वरी। माला पुस्तक पाशसांकुशधरी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। शत्रत्राणकरी महाभयकरी माता कृपा सागरी साक्षान्मोक्षकरी सदा शिवकरी विश्वेश्वरी श्रीधरी। दक्षाक्रन्दकरी निरामयकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। अन्नपूर्णे सदा पूर्णे शंकर प्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि च पार्वती। माता च पार्वती देवी पिता देवो महेश्वरः बान्धवाः शिवभक्ताश्च स्वदेशे भुवनत्रयम्। नित्यानन्दकरी वराभयकरी सौन्दर्यरत्नाकरी निर्धूताखिलघोरपावनकरी प्रत्यक्ष माहेश्वरी। प्रालेयाचल वंश पावन करी, काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी, मातान्नपूर्णेश्वरी। नाना रत्न विचित्र भूषण करी, हेमांबराडंबरी मुक्ताहार विलंबमान विलसत् वक्षोज कुंभांतरी। काश्मीरा गरुवासिता रुचिकरी, काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी, मातान्नपूर्णेश्वरी। योगानंद करी रिपुक्षय करी, धर्मार्थ निष्ठा करी, चंद्रार्कानल भासमान लहरी, त्रैलोक्य रक्षा करी। सर्वैश्वर्य समस्त वांछित करी, काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी, मातान्नपूर्णेश्वरी। कैलासाचल कंदरालय करी, गौरी उमा शंकरी कौमारी निगमार्थ गोचर करी, ओंकार बीजाक्षरी। मोक्ष द्वार कपाट पाटन करी, काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी, मातान्नपूर्णेश्वरी। दृश्यादृश्य विभूति वाहन करी, ब्रह्मांड भांडोदरी लीला नाटक सूत्र भेदन करी, विज्ञान दीपांकुरी। श्री विश्वेश मनः प्रसादन करी, काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी, मातान्नपूर्णेश्वरी। उर्वी सर्वजनेश्वरी भगवती मातान्नपूर्णेश्वरी, वेणी नील समान कुंतलहरी, नित्यान्नदानेश्वरी। सर्वानंद करी सदा शुभ करी, काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी, मातान्नपूर्णेश्वरी। आदिक्षांत समस्त वर्णन करी, शंभोस्त्रिभावा करी, काश्मीरा त्रिजलेश्वरी त्रिलहरी, नित्यांकुरा शर्वरी। कामाकांक्ष करी जनोदय करी, काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी, मातान्नपूर्णेश्वरी। देवी सर्वविचित्र रत्न रचिता, दाक्षायणी सुंदरी वामे स्वादुपयोधरा प्रियकरी, सौभाग्य माहेश्वरी। भक्ताभीष्ट करी सदा शुभ करी, काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी, मातान्नपूर्णेश्वरी। चंद्रार्कानल कोटि कोटि सदृशा, चंद्रांशुबिंबाधरी चंद्रार्काग्नि समान कुंडलधरी, चन्द्रार्कवर्णेश्वरी। माला पुस्तकपाशसाङ्कुशधरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलम्बन करी मातान्नपूर्णेश्वरी। शत्रत्राणकरी महाभयकरी माता कृपा सागरी। साक्षान् मोक्षकरी सदा शिवकरी विश्वेश्वरी श्रीधरी। दक्षाक्रन्दकरी निरामयकरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलम्बन करी मातान्नपूर्णेश्वरी। अन्नपूर्णे सदा पूर्णे शंकर प्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि च पार्वती। माता च पार्वती देवी पिता देवो महेश्वरः। बान्धवाः शिवभक्ताश्च स्वदेशे भुवनत्रयम्। नित्यानन्दकरी वराभयकरी सौन्दर्यरत्नाकरी। निर्धूताखिलघोरपावनकरी प्रत्यक्ष माहेश्वरी। प्रालेयाचलवंशपावनकरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलम्बन करी मातान्नपूर्णेश्वरी। नानारत्नविचित्रभूषणकरी हेमाम्बराडम्बरी। मुक्ताहारविलम्बमानविलसत् वक्षोजकुम्भान्तरी। काश्मीरागरुवासितारुचिकरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलम्बन करी मातान्नपूर्णेश्वरी। योगानन्दकरी रिपुक्षयकरी धर्मार्थनिष्ठाकरी। चन्द्रार्कानलभासमानलहरी त्रैलोक्यरक्षाकरी। सर्वैश्वर्यसमस्तवाञ्छितकरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलम्बन करी मातान्नपूर्णेश्वरी। कैलासाचलकन्दरालयकरी गौरी उमा शंकरी। कौमारी निगमार्थगोचरकरी ओंकार बीजाक्षरी। मोक्षद्वारकपाटपाटनकरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलम्बन करी मातान्नपूर्णेश्वरी। दृश्यादृश्यविभूतिवाहनकरी ब्रह्माण्डभाण्डोदरी। लीलानाटकसूत्रभेदनकरी विज्ञानदीपाङ्कुरी। श्रीविश्वेशमनः प्रसादनकरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलम्बन करी मातान्नपूर्णेश्वरी। उर्वी सर्वजनेश्वरी भगवती मातान्नपूर्णेश्वरी। वेणी नील समान कुंतलहरी नित्यान्नदानेश्वरी। सर्वानंद करी सदा शुभ करी काशीपुराधीश्वरी। भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। आदिक्षांत समस्त वर्णन करे शंभोस्त्रिभावा करी काश्मीरात्रिजलेश्वरी त्रिलहरी नित्यांकुरा शर्वरी। कामाकांक्ष करी जनोदय करी काशीपुराधीश्वरी। भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। देवी सर्वविचित्र रत्न रचिता दाक्षायणी सुंदरी। वामे स्वादुपयोधरा प्रियकरी सौभाग्यमाहेश्वरी। भक्ताभीष्टकरी सदा शुभकरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। चंद्रार्कानलकोटि सदृशा चंद्राशुबिंबाधरी। चंद्रार्काग्निसमान कुंडलधरी चंद्रार्कवर्णेश्वरी। माला पुस्तक पाशसांकुशधरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। शत्रत्राणकरी महाभयकरी माता कृपा सागरी। साक्षान्मोक्षकरी सदा शिवकरी विश्वेश्वरी श्रीधरी। दक्षाक्रन्दकरी निरामयकरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। अन्नपूर्णे सदा पूर्णे शंकर प्राणवल्लभे। ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि च पार्वती। माता च पार्वती देवी पिता देवो महेश्वरः। बान्धवाः शिवभक्ताश्च स्वदेशे भुवनत्रयम्। नित्यानन्दकरी वराभयकरी सौन्दर्यरत्नाकरी। निर्धूताखिलघोरपावनकरी प्रत्यक्ष माहेश्वरी। प्रालेयाचलवंशपावनकरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। नानारत्नविचित्रभूषणकरी हेमाम्बराडम्बरी। मुक्ताहारविलम्बमानविलसत् वक्षोजकुम्भान्तरी। काश्मीरागरुवासितारुचिकरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। योगानंद करे रिपुक्षय करे। धर्मार्थ निष्ठा करी, चंद्रार्कानल भासमान लहरी, त्रैलोक्य रक्षा करी। सर्वैश्वर्य समस्त वांछित करी, काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी, मातान्नपूर्णेश्वरी। कैलासाचल कंदरालय करी, गौरी उमा शंकरी, कौमारी निगमार्थ गोचर करी, ओंकार बीजाक्षरी। मोक्ष द्वार कपाट पाटन करी, काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी, मातान्नपूर्णेश्वरी। दृश्यादृश्य विभूति वाहन करी, ब्रह्मांड भांडोदरी, लीला नाटक सूत्र भेदन करी, विज्ञान दीपांकुरी। श्री विश्वेश मनः प्रसादन करी, काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी, मातान्नपूर्णेश्वरी। उर्वी सर्वजनेश्वरी भगवती, मातान्नपूर्णेश्वरी, वेणी नील समान कुंतलहरी, नित्यान्नदानेश्वरी। सर्वानंद करी सदा शुभ करी, काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी, मातान्नपूर्णेश्वरी। आदिक्षांत समस्त वर्णन करे, शंभोस्त्रिभावा करी, काश्मीरात्रिजलेश्वरी त्रिलहरी, नित्यांकुरा शर्वरी। कामाकांक्ष करी जनोदय करी, काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी, मातान्नपूर्णेश्वरी। देवी सर्वविचित्र रत्न रचिता, दाक्षायणी सुंदरी, वामे स्वादुपयोधरा प्रियकरी, सौभाग्यमाहेश्वरी। भक्ताभीष्ट करी सदा शुभ करी, काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी, मातान्नपूर्णेश्वरी। चंद्रार्कानल कोटि कोटि सदृशा, चंद्राशुबिंबाधरी, चंद्रार्काग्नि समान कुंडलधरी, चंद्रार्कवर्णेश्वरी। माला पुस्तक पाशसांकुशधरी, काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी, मातान्नपूर्णेश्वरी। शत्रत्राण करी महाभय करी, माता कृपा सागरी, साक्षान् मोक्ष करी सदा शिव करी, विश्वेश्वरी श्रीधरी। दक्षाक्रंद करी निरामय करी, काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी, मातान्नपूर्णेश्वरी। अन्नपूर्णे सदा पूर्णे शंकर प्राणवल्लभे ज्ञान वैराग्य सिद्ध्यर्थं भिक्षां देहि च पार्वती। माता च पार्वती देवी पिता देवो महेश्वरः बान्धवाः शिवभक्ताश्च स्वदेशे भुवनत्रयम्। नित्यानंद करी वराभयकरी सौंदर्य रत्नाकरी निर्धूताखिल घोर पावन करी प्रत्यक्ष माहेश्वरी। प्रालेयाचल वंश पावन करी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। नाना रत्न विचित्र भूषण करी हेमांबराडंबरी मुक्ताहार विलंबमान विलसत् वक्षोजकुंभांतरी। काश्मीरागरुवासितारुचिकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। योगानंद करी रिपुक्षय करी धर्मार्थनिष्ठा करी चंद्रार्कानल भासमान लहरी त्रैलोक्य रक्षा करी। सर्वैश्वर्य समस्त वांछित करी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। कैलासाचल कंदरालय करी गौरी उमा शंकरी कौमारी निगमार्थ गोचर करी ओंकार बीजाक्षरी। मोक्ष द्वार कपाट पाटन करी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। दृश्यादृश्य विभूति वाहन करी ब्रह्मांड भांडोदरी लीला नाटक सूत्र भेदन करी विज्ञान दीपांकुरी। श्री विश्वेश मनः प्रसादन करी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। उर्वी सर्वजनेश्वरी भगवती मातान्नपूर्णेश्वरी वेणी नील समान कुंतलहरी नित्यान्नदानेश्वरी। सर्वानंद करी सदा शुभ करी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। आदिक्षांत समस्त वर्णन करी शंभोस्त्रिभावा करी काश्मीरात्रिजलेश्वरी त्रिलहरी नित्यांकुरा शर्वरी। कामाकांक्ष करी जनोदय करी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी। मातान्नपूर्णेश्वरी। देवी सर्वविचित्ररत्नरचिता दाक्षायणी सुन्दरी। वामे स्वादुपयोधरा प्रियकरी सौभाग्यमाहेश्वरी। भक्ताभीष्टकरी सदा शुभकरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी। चन्द्रार्कानलकोटिकोटिसदृशा चन्द्रांशुबिम्बाधरी। चन्द्रार्काग्निसमानकुण्डलधरी चन्द्रार्कवर्णेश्वरी। माला पुस्तकपाशसाङ्कुशधरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी। शत्रत्राणकरी महाभयकरी माता कृपा सागरी। साक्षान्मोक्षकरी सदा शिवकरी विश्वेश्वरी श्रीधरी। दक्षाक्रन्दकरी निरामयकरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी। अन्नपूर्णे सदा पूर्णे शङ्कर प्राणवल्लभे। ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि च पार्वती। माता च पार्वती देवी पिता देवो महेश्वरः। बान्धवाः शिवभक्ताश्च स्वदेशे भुवनत्रयम्। नित्यानन्दकरी वराभयकरी सौन्दर्यरत्नाकरी। निर्धूताखिलघोरपावनकरी प्रत्यक्षमाहेश्वरी। प्रालेयाचलवंशपावनकरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी। नानारत्नविचित्रभूषणकरी हेमाम्बराडम्बरी। मुक्ताहारविलम्बमानविलसत् वक्षोजकुम्भान्तरी। काश्मीरागरुवासितारुचिकरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी। योगानन्दकरी रिपुक्षयकरी धर्मार्थनिष्ठाकरी। चन्द्रार्कानलभासमानलहरी त्रैलोक्यरक्षाकरी। सर्वैश्वर्यसमस्तवाञ्छितकरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी। कैलासाचलकन्दरालयकरी गौरी उमा शङ्करी। कौमारी निगमार्थगोचरकरी ओंकार बीजाक्षरी। मोक्षद्वार कपाट पाटन करी काशीपुराधीश्वरी। भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। दृश्यादृश्य विभूति वाहन करी ब्रह्मांड भांडोदरी। लीला नाटक सूत्र भेदन करी विज्ञान दीपांकुरी। श्री विश्वेश मनः प्रसादन करी काशीपुराधीश्वरी। भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। पूर्वे सर्वजनेश्वरी भगवती मातान्नपूर्णेश्वरी। वेणी नील समान कुंतलहरी नित्यान्नदानेश्वरी। सर्वानंद करी सदा शुभ करी काशीपुराधीश्वरी। भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। आदिक्षांत समस्त वर्णन करी शंभोस्त्रिभावा करी काश्मीरात्रिजलेश्वरी त्रिलहरी नित्यांकुरा शर्वरी। कामाकांक्ष करी जनोदय करी काशीपुराधीश्वरी। भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। देवी सर्वविचित्र रत्न रचिता दाक्षायणी सुंदरी। वामे स्वादुपयोधरा प्रियकरी सौभाग्यमाहेश्वरी। भक्ताभीष्टकरी सदा शुभकरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। चंद्रार्कानल कोटि कोटि सदृशा चंद्राशुबिंबाधरी। चंद्रार्काग्निसमान कुंडलधरी चंद्रार्कवर्णेश्वरी। माला पुस्तक पाशसांकुशधरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। शत्रत्राणकरी महाभयकरी माता कृपा सागरी। साक्षान्मोक्षकरी सदा शिवकरी विश्वेश्वरी श्रीधरी। दक्षाक्रन्दकरी निरामयकरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। अन्नपूर्णे सदा पूर्णे शंकर प्राणवल्लभे। ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि च पार्वती। माता च पार्वती देवी पिता देवो महेश्वरः। बान्धवाः शिवभक्ताश्च स्वदेशे भुवनत्रयम्। नित्यानन्दकरी वराभयकरी सौन्दर्यरत्नाकरी। निर्धूताखिलघोरपावनकरी प्रत्यक्षमाहेश्वरी। प्रालेयाचलवंशपावनकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। नाना रत्न विचित्र भूषण करी हेमांबराडंबरी मुक्ताहार विलंबमान विलसत् वक्षोजकुंभांतरी। काश्मीरागरुवासितारुचिकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। योगानंद करी रिपुक्षय करी धर्मार्थ निष्ठा करी चंद्रार्कानल भासमान लहरी त्रैलोक्य रक्षा करी। सर्वैश्वर्य समस्त वांछित करी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। कैलासाचल कंदरालय करी गौरी उमा शंकरी कौमारी निगमार्थ गोचर करी ओंकार बीजाक्षरी। मोक्ष द्वार कपाट पाटन करी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। दृश्यादृश्य विभूति वाहन करी ब्रह्मांड भांडोदरी लीला नाटक सूत्र भेदन करी विज्ञान दीपांकुरी। श्री विश्वेश मनः प्रसादन करी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। उर्वी सर्वजनेश्वरी भगवती मातान्नपूर्णेश्वरी वेणी नील समान कुंतलहरी नित्यान्नदानेश्वरी। सर्वानंद करी सदा शुभ करी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। आदिक्षांत समस्त वर्णन करी शंभोस्त्रिभावा करी काश्मीरात्रिजलेश्वरी त्रिलहरी नित्यांकुरा शर्वरी। कामाकांक्ष करी जनोदय करी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। देवी सर्वविचित्र रत्न रचिता दाक्षायणी सुंदरी वामे स्वादुपयोधरा प्रियकरी सौभाग्यमाहेश्वरी। भक्ताभीष्टकरी सदा शुभकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। चंद्रार्कानलकोटिकोटिसदृशा चंद्रांशुबिंबाधरी चंद्रार्काग्निसमानकुण्डलधरी चंद्रार्कवर्णेश्वरी। माला पुस्तक पाशसांकुशधरी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। शत्रत्राणकरी महाभयकरी माता कृपा सागरी साक्षान्मोक्षकरी सदाशिवकरी विश्वेश्वरी श्रीधरी। दक्षाक्रन्दकरी निरामयकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी। अन्नपूर्णे सदा पूर्णे शंकर प्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि च पार्वती। माता च पार्वती देवी पिता देवो महेश्वरः बान्धवाः शिवभक्ताश्च स्वदेशे भुवनत्रयम्।